ऊर्जे ऊर्जे त्वात्वायवः वायवस्थस्थदेवः देवो वः वः सविता सविता प्रार्पयतु अर्पयतु श्रेष्ठतमाय श्रेष्ठतमाय कर्मणे श्रेष्ठतमानेति श्रेष्ठतमाय कर्मण आप्यारिध्वम् आप्यारिध्वमग्न्याः अग्न्या इन्द्राय इन्द्राय भागम् भागम् प्रजापतिः प्रजापतिरनमीवाः प्रजापतिरिति प्रजापतिः अनमीवा अलक्ष्माः अलक्ष्मा मावः वस्तेनः स्तेन ईशत माघषग्ंसः अघषग्ंसो ध्रुवाः अघषग्ंस इत्यघषग्ंसः ध्रुवा अस्मिन् गोपतौ स्यात् गोपताविति गोपतौ स्यात् बह्वीर्यजमानस्य पशून्यजमानस्य बह्वीः स्यात् गोपतावस्मिन् ध्रुवा अघषग्ंसो मेषतस्तेनो भूमा लक्ष्मा अनमीवाः प्रजापतिर्भागमिन्द्रायाज्ञाः प्यारिध्वमा कर्मणे श्रेष्ठतमायार्पयतु प्रसविता वो देवस्थपालवस्फूर्जे त्वेखे इखे त्वात्पूर्जे ऊर्जे त्वात्वायवः वायवस्थस्थदेवः देवो वः वः सविता सविता प्रार्पयतु अर्पयतु श्रेष्ठतमाय श्रेष्ठतमाय कर्मणे श्रेष्ठतमानेति श्रेष्ठतमाय कर्मण आप्यायध्वमग्न्याः अग्न्या इन्द्राय भागम् भागम् प्रजापतिः प्रजापतिरनमीवाः प्रजापतिरिति प्रजापतिः अनमीवा अलक्ष्माः अलक्ष्मा मावः वस्तेनः स्तेन ईशत माघषग्ंसः अघषग्ंसो ध्रुवाः अघषग्ंस इत्यघषग्ंसः ध्रुवा अस्मिन् गोपतौ स्यात् गोपताविति गोपतौ स्यात् बह्वीर्यजमानस्य पशून् पाहि पशून्यजमानस्य बह्वीः स्यात् गोपतावस्मिन् ध्रुवा अघषग्ंसो मेषतस्तेनो भूमा लक्ष्मा अनमीवाः प्रजापतिर्भागमिन्द्रायाज्ञाः प्यारिध्वमा कर्मणे श्रेष्ठतमायार्पयतु प्रसविता वो देवस्थपालवस्फूर्जे त्वेखे इखे त्वात्पूर्जे ऊर्जे त्वात्वायवः वायवस्थस्थदेवः देवो वः वः सविता अर्पयतु श्रेष्ठतमाय कर्मणे श्रेष्ठतमायेति श्रेष्ठतमाय कर्मण आप्यायध्वमग्न्याः अग्न्या इन्द्राय भागम् प्रजापतिरनमीवाः प्रजापतिरिति प्रजापतिः अनमीवा अलक्ष्माः अलक्ष्मा मावः वस्तेनः स्तेन ईश
ईशत ईशतमा माघषड्गुंसः अघषड्गुंसो ध्रुवाः अघषड्गुंस इत्यघषड्गुंसः ध्रुवा अस्मिन् गोपतौ स्यात् गोपतविति गोपतौ स्यात् बह्वीर्जजमानस्य पशून् पाहीति पाहि हरि ॐ वसोः पवित्रम् अद्भुत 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 काशी में इतिहास अद्भुत